अष्टचत्वारिंशत् सर्गः ब्रह्मास्त्रेण हनुमद्बन्धनम्। ततस्तु रक्षोऽधिपतिर्महात्मा हनूमताक्षे निहते कुमारे मनः समाधाय ततेन्द्रकल्पम् समाधिदेशेन्द्रजितं सरोषम्। त्वम् अस्त्रविच्चस्त्रविदां वरिष्ठः सुरासुराणामपि शोकदाता सुरेषु सेन्द्रेषु च दृष्टकर्मा पितामहाराधन सञ्चितास्त्रः तवास्त्रबलमासाद्य नासुरा न मरुद्गणाः न शेकुः समरे स्थातुं सुरेश्वर समाश्रिताः न कश्चित् त्रिषु लोकेषु संयुगे न गतश्रमः भुजवीर्याभिगुप्ता च तपसा चाभिरक्षितः देशकालविभागज्ञस्तवमेव मतिसत्तमः न ते शक्यं समरेषु कर्मणा न ते अस्त्य कार्यम् अतिपूर्वमन्त्रेण मन्त्रणे न सोऽस्ति कश्चित् त्रिषु सङ्ग्रहेषु वै न वेदयस्तेऽस्त्रबलं बलं च ते मम अनुरूपं तपसो बलं च ते पराक्रमश्चास्त्रबलं च संयुगे न त्वां समासाद्य रणावमर्दे मनःश्रमं गच्छति निश्चितार्थम्। तेन बद्धस्ततोऽस्त्रेण राक्षसेन स वानरः अभवन्निर्विचेष्टश्च पपात च महीतले निहताः किङ्कराः सर्वे जम्बुमाली च राक्षसः मात्यपुत्रा वीराश्च पञ्चसेनाग्रनायकाः बलानि सुसमृद्धानि साश्वनागरतानि च सहोदरस्ते दयितः कुमारोऽक्षश्च सूदितः महीतेष्वेव मे सारो यस्त्वय्यरि निषूदनः इदं हि दृष्ट्वा मतिमन् महद्बलं कपेः प्रभावं च पराक्रमं च स्वमात्मनश्चापि समीक्ष्य सारं कुरुष्वेगं स्वबलानुरूपं बलावमर्दस्त्वयि सन्निकृष्टे यथा गतेषां यतिशान्तशत्रौ तथा समीक्ष्यात्मबलं परं च समारभस्वास्त्रविदां वरिष्ठ न वीरसेना गणशोच्यवन्ति न वज्रमादाय विशालसारं न मारुतस्यास्ति गतिप्रमाणं न चाग्निकल्पः कर्णेन हन्तुं तमेवमर्थं प्रसमीक्ष्य सम्यक् सकर्म साम्याद्धि समाहितात्मा स्मरंश्च दिव्यं धनुषोऽस्त्रवीर्यं व्रजाक्षतं कर्म समारभस्व न कल्वियं मतिश्रेष्ठा यत्त्वां सम्प्रेषयाम्यहम् इयं च राजधर्माणां क्षत्रस्य च मतिर्मता नानाशस्त्रैश्च सङ्ग्रामे वैशारद्यमरिन्दम अवश्यमेव बोद्धव्यं काम्यश्च विजयोरणे तथापि तु तद्वचनं निशम्य प्रदक्षिणं दक्षसुतप्रभावः चकार भर्तारमदीनसत्त्वो रणाय वीरः प्रतिपन्नबुद्धिः ततस्तैः स्वगणैरिष्टैरिन्द्रजित् प्रतिपूजितः युद्धोद्धतः कृतोत्साहः सङ्ग्रामं प्रत्यापद्यत श्रीमान् पद्मपलाशाक्षो राक्षसाधिपतेः सुतः निर्जगाम महातेजाः समुद्र इव पर्वसु स पक्षिराजोपमतुल्यवेगैर्जालैः चतुर्भिः स्थिततीक्ष्णदंष्ट्रैः रथं समायुक्त प्रसङ्गवेगं समारुरोहेन्द्रजिदिन्द्रकल्पः सरथी तन्वीनां श्रेष्ठ शत्रज्ञोऽस्त्रविशारदः रथेनाभिययौ क्षिप्रं हनूमान् यत्र सोऽभवत् स तस्य रथनिर्घोषं ज्यास्वनं कार्मुकस्य च निशम्य हरिवीरोऽसौ सम्प्रहृष्टतरोऽभवत् इन्द्रजिच्चापमादाय शितशल्यांश्च सायकान् हनुमन्तमभिप्रेत्य जगामरणपण्डितः तस्मिंस्ततः संयति जातहर्षे रणाय निर्गच्छति बाणपाणौ विषश्च सर्वाः कलुषा बभूवुर्मृगाश्च रौद्रा बहुधा विनेदुः समागता तत्र तु नागयक्षा महर्षयश्चक्रचराश्च सिद्धाः नभः समावृत्य च पक्षिसङ्गा विनेदुरुच्चैः परमप्रहृष्टायान्तं सरतं दृष्ट्वा पूर्णमिन्द्रजितं कविः विननादमहानादं व्यवधत च वेगवान् इन्द्रजित्तु रथं दिव्यम् आसितश्चित्रकार्मुकः धनुर्विस्फारयामास तडिदूदितनिस्वनं ततः समेता
अतितीक्ष्णवेगौ महाबलौ तौ रणनिर्विशङ्कौ कपिश्च रक्षोऽधिपतेश्च पुत्रः सुरासुरेन्द्राविव बद्धवैरौ च तस्य वीरस्य महारथस्य धनुष्मतः संयति सम्मतस्य शरप्रवेगं व्यहनत् प्रवृद्धः चचारमार्गे पितुरप्रमेयः ततः शरानायत तीक्ष्णशल्यानुसुपत्रिणा काञ्चन चित्रपुङ्खान् उमोच वीरः परवीरहन्ता सुसम्नतान् वज्रनिपातवेगान् सदस्य तु स्यन्दननिस्वनं च मृदङ्गभेरीपटः स्वनं च विकृष्यमाणस्य च कार्मुकस्य निशम्य घोषं पुनरुत्पपात शराणामन्तरेष्वाशु व्यवर्तत महाकविः हरिस्तस्याभिलक्ष्यस्य मोहयं लक्ष्य सङ्ग्रहम् शराणामग्रतस्तस्य पुनः समभिवर्तत प्रसार्य हस्तौ हनुमानुत्पपातानिलात्मजः तावुभौ वेगसम्पन्नौ रणकर्मविशारदौ सर्वभूतमनोग्राही चक्रतुर्युद्धमुत्तमम् हनुमतो वेगनराकसोऽन्तरम् न मारुतिस्तस्य महात्मनोऽन्तरम् परस्परं निर्विशहौ बभूवतुः समेत्यतौ देव समानविक्रमौ ततस्तु लक्ष्ये स विहन्यमाने शरेष्वमोघेषु च सम्पतत्सु जगामचिन्ता महतीं महात्मा समाधिसंयोग समाहितात्मा ततो मतिं राक्षसराजसूनु चकार तस्मिन् हरिवीरमुख्ये अवद्यतां तस्य कपे समीक्ष कथं निगच्छे निग्रहार्थं ततः पैतामहं वीरसोऽस्त्रमस्त्रविशारदः संददे सुमहातेजासं हरिप्रवरं प्रति अवद्योऽयमिति ज्ञात्वा तमस्त्रेणास्त्रतत्त्ववित् निजग्राह महाबाहुर्मारुतात्मजम् इन्द्रजित् तेन बद्धसतोऽस्त्रेण राक्षसेन स वानरः भवन्निर्विचेष्टश्च पपात च महीतले ततोऽथ बुद्ध्वा स तदस्त्रबन्धं प्रभोः प्रभावाद्विगतात्मवेगः पितामहानुग्रहमात्मनश्च विचिन्तयामास हरिप्रवीरः ततः स्वायम्भुवे मन्त्रैर्ब्रह्मास्त्रम् अभिमन्त्रितम् हनुमान् चिन्तयामास वरदानं पितामहात् न मेऽस्य बन्धस्य च शक्तिरस्ति विमोक्षणे लोकगुरोः प्रभावात् इत्येव मत्वा विहितोऽत्र बन्धो मयात्मयोनेरनुवर्तितव्यः स वीर्यमस्त्रस्य कपिर्विचार्य पितामहानुग्रहमात्मनश्च विमोक्षशक्तिं परिचिन्तयित्वा पितामहाज्ञामनुवर्तते स्म अस्त्रेणापि बद्धस्य भयं मम न जायते पितामहं महेन्द्राभ्यां रक्षितस्यानिलस्य च ग्रहणे चापि रक्षोभिर्महान् मे गुणदर्शनः राक्षसेन्द्रेण संवादस्तस्मात् गृह्णन्तो मां परे स निश्चितार्थः परवीरहन्ता समीक्ष्य कारी विनिवृत्तचेष्टः परैः प्रसह्य विगतैर्निगृह्य प्रनादतैस्तैः परिभत्स्यमानः ततस्तं राक्षसा दृष्ट्वा निर्विचेष्टमरिन्दमं भवन्दूषण पल्कैश्च द्रुमचीरैश्च संहतैः स रोचयामास परैश्च वन्दनं प्रसह्य वीरे अभिनिग्रहं च कौतूहलान् मां यदि राक्षसेन्द्रो द्रष्टुं व्यवस्येदिति निश्चितार्थः स बद्धस्तेन वल्केन विमुक्तोऽस्त्रेण वीर्यवान् अस्त्रबन्धः स चान्यं हीनबन्धमनुवर्तते अतेन्द्रजित्तु द्रुमचीरबद्धं विचार्य वीरः कविसत्तमं तं विमुक्तमस्त्रेण जगामचिन्तां नान्येन बुद्धो यनुवर्ततेऽस्त्रम् अहो महत्कर्म कृतं निरर्थकं न राक्षसैर्मन्त्रगतैर्विमृष्टा पुनश्च नास्त्रे बृहतेऽस्त्रमन्यत् प्रवर्तते संशयिताः स्म सर्वे अस्त्रेण हनुमान् मुक्तो नात्मानम् अवबुध्यत क्लिश्यमाणस्तु रक्षोभिस्तैश्च वन्दे निपीडितः हन्यमानस्ततः क्रूरैः
राक्षसैकाष्टमुष्टिभिः समीपं राक्षसेन्द्रस्य प्राकृष्यत स वानरः अतेन्द्रजित्तं प्रसमीक्ष्य मुक्तम् अस्त्रेण बद्धं द्रुमचीरसूत्रैः व्यदर्शयत्तत्र महाबलं तं हरिप्रवीरं सगणाय राज्ञे तं मत्तमिव मातङ्गं बद्धं कपिवरोत्तमं राक्षसा राक्षसेन्द्राय रावणाय न्यवेदयन् को अयं कस्य कृतो वात्र किं कार्यं को व्यपाश्रयः इति राक्षसवीराणां तत्र सञ्जज्ञिरे कथाः हन्यतां दह्यतां वापि भक्ष्यतामिति च परे राक्षसास्तत्र संक्रुद्धाः परस्परमथा ब्रुवन् अतीत्यमार्गं सहज महात्मा स तत्र रक्षोऽधिपपादमूले ददर्श राज्ञ परिचारवृद्धान् गृहं महारत्नविभूषितं च तददर्श महातेजा रावणः कपिसत्तमं राक्षोभिर्विविधाकारैः कृष्यमाणमितस्ततः राक्षसाधिपतिं चापि वदर्श कपिसत्तमः तेजोबलसमायुक्तं तपन्तमिव भास्करं सरोषसंवर्तित ताम्रदृष्टिः दशाननस्तं कपिमन्ववेक्ष्य अतोपविष्टान् कुलशीलवृद्धान् समादिशत्तम् प्रतिमन्त्रिमुख्यान् यथाक्रमं तैः स कपिर्विपृष्टः कार्यार्थमर्थस्य च मूलमादौ निवेदयामास हरीश्वरस्य दूतसकाशादहमागतोऽस्मि इति श्रीमद् रामायणे सुन्दरकाण्डे 48 सर्गः।